Chapter 6, Sloka 40. Shri Bhagavan Uvacha. Shri Bhagavan Uvacha. Shri Bhagavan Uvacha. Partha Naivehana Mutra. Partha Naivehana Mutra. Partha Naivehana Mutra. Vinashastasya Vidyate. Vinashastasya Vidyate. विनाशस्तस्य विद्यते श्रीभगवान् उवाच पार्थ नैवेह पुत्र विनाशस्तस्य विद्यते श्रीभगवान् उवाच पार्थ नैवेह पुत्र विनाशस्तस्य विद्यते श्रीभगवान् उवाच पार्थ नैवेह पुत्र विनाशस्तस्य विद्यते श्री भगवान् उवाच पार्थ नैवेहनामुत्र विनाशस्तस्य विद्यते श्री भगवान् उवाच पार्थ नैवेहनामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् न हि कल्याणकृत् कश्चित् न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति दुर्गतिं तात गच्छति दुर्गतिं तात गच्छति न हि कल्याणकृत् कश्चित् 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 दुर्गतिं तात गच्छति श्री भगवान् उवाच पार्थ नैवेहनामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.